ॐ श्री गुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्री महागणपतये नमः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। शीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्धानः इत्युक्तः शिक्षाध्यायः। सह नौ यशः सह नौ ब्रह्मवर्चसम् अथातः संहिताया उपनिषदं व्याख्यास्यामः। पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते। अताधिलोकम् पृथिवी पूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम् अथादिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथादिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्या सन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथाभिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधरानुः पूर्वरूपम् उत्तरानुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासंहिताः। य एव वेद महासंहिता व्याख्यातावेन सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽयमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरम् मे विचर्षणम् जिह्वा मे मधुमत्तमा करिणाभ्याम् भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतम् मे गोपाय आवहै देवि दैवाना कुर्वाणा क्षीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशाम् पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोचनेशानि स्वाहा श्रेयान्वस्य सोसानि स्वाहा तन्त्वाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाके निभगाहन्द्वयमृजे स्वाहा यथा प्रवदायन्ति यथा मासार्जरम् एवम् माम् ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा पृथिवीशोऽसि प्रमापाहि प्रमापद्यस्व भूर्भुवस्सु परिदिवा एतास्तिस्रो व्याहृतयः तासामुहस्मैताम् चतुर्थीम् महानमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अंगान्यन्या देवता
भूरिदिवा अयम् लोकः भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिदिवा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिदिवार्चः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिदि वै प्राणः भुव इत्यपानः सुवरिदिव्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एता शतस्यश्चतुर्धा शतस्रश्चतस्रो व्याहृदयः तायो वेद स वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति स येषोऽन्तर्हृदयाकाशः तस्मिन्नयम् पुरुषो मनोमयः अमृतो हिरण्मयः ऐतरेण तालुके यजेजश्च न इवावलम्बते सेन्द्रयोनिः यत्रासो केशान्तो विवर्तते व्यपोक्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्म प्राणारामम् मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीनयोग्यो वास्व पृथिव्यन्तरिक्षम् ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणोऽव्यानो बाण उदानः समानः चक्षुश्रोत्रम् मनोवाक्तके चर्ममागुंसग्निस्नावास्ति मज्जा एतदधिविधाय ऋषिरबोधते पान्तम् वा इदगम् सर्वम् पान्तेनैव पान्तग्निस्पृणोतीति ओमिति ब्रह्म ओमितीदगम् सर्वम् ओमित्येतदनुकृतिः अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुंशोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युप्रतिघरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसोधि ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्षयणाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अधिदयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजाज स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवताराधीरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने ये वेदिनाको मोद्गल्यः तद्धितपस्तद्धितपः अहम् वृक्षस्य रेरिव कीर्तिपृष्ठगिरेरिव ऊर्ध्वपवित्रो भाजिनीव स्वमृतमस्मि द्रविणगुम् सवर्चसम् सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवदनम् वेदमनोदाचार्योऽन्ते वाजिनमनुशास्ति सत्यम् वद धर्मम् चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियम् धनमाहृत्य प्रजादन्तुम् मा व्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमदितव्यम् देवपितृकार्याभ्याम् न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव
यान्यनवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि ये केशास्मच्छेयागुंसो ब्राह्मणाः तेषां त्वया धनेन प्रश्वरितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः संहर्षिणः युक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यादेशो ये तत्र ब्राह्मणाः संहर्षिणः युक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तेजो वर्तेरन् तथा तेजो वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुभास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् हृदयादिशम् सत्यमवादिशम् तन्मावीर तद्भक्तारमावीर आवीर्भक्तारम् ॐ शान्तिः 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 हरिः ॐ।